अस्तु तत्र एवमस्ति यत्नेन अनुमितः अपि कुशलैः अनुमातृभिः यत्नेन अनुमितः अपि अर्थः नाम तत्त्वं किं भवति अभियुक्ततरैः कणादादिभिः किं करोति अन्यथैव किञ्चित् भिन्नरूपेण अन्यथैव इत्युक्ते किञ्चित् भिन्नरूपेण कीदृशरूपेण परमाणुः जगत्कारणम् इत्येवं रूपेण उपपाद्यते एवं तद् अन्यैरपि अन्यथा इति ततश्च युक्तमुक्तं च नगा तेन कारणेन वयं किम् उक्तवन्तः न चागमादृते धर्म तर्केण व्यवतिष्ठते इति अस्माकं मतं वैयाकरणानां मतम् अस्माकं मतं वयम् उपस्थापितवन्तः अस्माकं मतं किमस्ति आगमाद् विना वयं स्टार्टिंग अस्माकं 29th कारिका 29th कारिका 30तम कारिका स्पष्टम् उक्तम् अस्माभिः 30तमा कारिका अस्ति न चागमादृते नान्य न चागमादृते धर्म तर्केण व्यवतिष्ठते आगमेन विना धर्मः अधर्मः इति विषये एवं निर्णयः न भवति आगमः शब्दः प्रमाणं तत्र शब्द एव प्रमाणं कस्य शब्दः आप्तानां शिष्टानां प्रमाणं तत्र शिष्टैः यदुच्यते तत् प्रमाणम् इति अस्माभिः उक्तं तत्र तर्केण न भवति तत् इति एतैः न चागमादृते कारण पूर्वं किम् उक्तम् अस्माभिः उक्तं न लोकान्नो लौकिकाः शब्दाः वैदिकाः किमर्थं व्याकरणम् इति एकः प्रश्नः द्वितीयः प्रश्नः अयं शब्दः साधुः गोशब्दवत् इति हेतुवादः हेतुवादेन धर्मस्य साधुत्वम् असाधुत्वम् इति विषये धर्मः कः इति किं न भवति तर्केण न व्यवतिष्ठते तर्केण वयं तत् कर्तुं न शक्नुमः इति न चागमादृते धर्म तर्केण व्यवतिष्ठते इति यतः यत्नेन विवेचिता अपि आगमानपेक्षाः पुरुषोत्प्रेक्षा मात्र निबन्धनाः तर्काः अव्यवस्थिताः भवन्ति इति अर्थात् यत्नेन विवेचितापि ते प्रयासं न कृतवन्तः इति वयं न वदामः ते तर्कं कर्तुं बहु प्रयत्नं कृतवन्तः महत्या चिन्तया ते कृतवन्तः तत्र अस्माकं संशयः नास्ति तदेव वयम् उक्तवन्तः यत्नेन विवेचिता अपि महता यत्नेन विवेचिता अपि आगम अनपेक्षाः परन्तु आगमस्य आधारः यदि तत्र नास्ति आगम अनपेक्षाः आगमस्य अपेक्षां न कुर्वन्ति चेत् प्रेक्षा मात्र निबन्धनाः ते कीदृशाः भवन्ति केवलं पुरुषस्य कपोलकल्पना अस्ति उत्प्रेक्षा नाम संभावना उत्प्रेक्षा नाम पुरुषोत्प्रेक्षा नाम पुरुषस्य संभावना एवं एतदेवं स्यात् इति तर्हि पुरुषोत्प्रेक्षा मात्र निबन्धनाः सन्ति एते तर्काः ते अव्यवस्थिताः भवन्ति ते तु व्यवस्थिताः भवितुं न शक्नुवन्ति इति तस्मात् न आगम्य इत्यर्थे केवलेन तर्केण प्रत्यवस्थातव्यम् इति तथा च तत्र तर्क अस्तु तदा अन्यः तदिदानीं तर्हि अन्ततः गत्वा एतैः पञ्चभिः कारिकाभिः अस्माभिः किं प्रतिपादितम् अस्माकं मतम् उपस्थापितम् अर्थात् अनुमानेन धर्म प्रतिष्ठा न भवति अनुमानेन तर्केण वा हेतुवादेन वा धर्मः न व्यवतिष्ठते इति लौकिक उदाहरणम् अनन्तरम् अन्य उदाहरणानि अपि स्वीकृत्य तत्र एताभिः पञ्चकारिकाभिः अयं विषयः प्रतिपादितः तत्र किं किमस्ति न चागमादृते धर्म तर्केण व्यवतिष्ठते ऋषीणामपि यज्ञानम् इति ततः आरभ्य एतत् निर्ज्ञातशक्तिर्द्रव्यस्य तां ताम् अर्थक्रियां प्रति अपि अभवत् यत्नेनानुमितोऽप्यर्थ कुशलैः अनुमातृभिः अभियुक्ततरैः अन्यैः एतस्याः कारिकायाः पुनरेकवारं वयम् अन्वयं पश्यामः कुशलैः अनुमातृभिः किं भवति यत्नेन अनुमितोऽपि अर्थः तत्र सर्वं स्पष्टमस्ति यत्नेन अनुमितः अन्वयः
यतः कुशलैः अनुमातृभिः नाम तस्य उदाहरणं तस्य तत्र दृष्टान्तं कपिलादिभिः यत्नेन अनुमितोऽप्यर्थः नाम यत्नेन ते किम् अनुमानं कृतवन्तः जगतः कारणं प्रधानम् इति एवम् अर्थः अन्यैः अभियुक्ततरैः कणादादिभिः अन्यदैव कथमन्यदैव परमाणुः जगत्कारणम् इत्येवं रूपेण ते उपपाद्यन्ते तर्हि कुत्र धर्मनियमः जातः इति एतावदुक्त्वा तत्र अनुमानस्य तर्केण अनुमानेन वा आगमस्य बाधा न भवति अथवा धर्मस्य व्यवस्था न भवति व्यवतिष्ठा एकवारं पठामः पुनः एकवारं पठित्वा वयम् अग्रे गच्छामः यत्नेनानुमितोऽप्यर्थः कुशलैरनुमातृभिः अभियुक्ततरैरन्यैः अन्यथैवोपपाद्यते ज्ञातं खलु अग्रे गच्छामः न विषयः स्पष्टः जातः तर्हि इदानीम् अग्रिमकारिकाद्वयं 35 अनन्तरं 36 अनुमानापेक्षया अभ्यासः नाम प्रमाणमस्ति अहं यदा आरम्भसमये उक्तमासीत् वाक्यपदीयकारः 35तमकारिकायाम् अभ्यासो नाम प्रमाणस्य चर्चां करोति एतद् अन्य दर्शनेषु वा कुत्रापि नास्ति अभ्यासः नाम प्रमाणं तद् अन्यत्र कुत्रापि नास्ति अन्यत्र भवन्तः प्रत्यक्षम् अनुमानम् उपमानं शब्द अर्थापत्ति अभाव इत्यादि सर्वं षड् प्रमाणपर्यन्तं भवन्तः जानन्ति तत्र किं प्रत्यक्षम् अनुमानम् उपमानं शब्दः अर्थापत्ति अभावः इति एतत् भवन्ति सर्वत्र परन्तु अत्र वाक्यपदीयकार्यस्य भर्तृहरेः कश्चन संकल्पः अथवा कश्चन अपरप्रमाणनिरूपणमस्ति अत्र एकस्यां कारिकायां 35 इति कारिका तत् अत्यन्तं महत्त्वपूर्णकारिका तेन कारणेन तत्र किमस्ति तत्र आचार्यः अभ्यासः नाम प्रमाणस्य चर्चां करोति तद् वस्तुतः अन्यैः कैरपि दार्शनिकैः तादृशं प्रमाणम् उक्तं नास्ति तर्हि अभ्यास नाम प्रमाणमस्ति यदा तदपि एकया दृष्ट्या प्रत्यक्षः एव अस्ति एकया दृष्ट्या अभ्यासः अपि प्रत्यक्षः एव अस्ति तर्हि पश्यामः वयं स कथं तत् प्रतिपादयति इति वयं पश्यामः 35तमा कारिका षट् तदनन्तरं पुनः तदपि अहं वदामि 36 अदृष्टप्रमाणं तदग्रिम एतदनन्तरम् अहं प्रतिपादयामि अदृष्टं नाम अभ्यासविषये पश्यामः तत्र परेषामसमाख्येयम् अभ्यासादेव जायते मणिरूप्यादिविज्ञानम् तद्विदाम्नानुमानिकम् पुनरेकवारं परेषामसमाख्येयम् अभ्यासादेव जायते मणिरूप्यादिविज्ञानम्
मणिरूपादिविज्ञानम् तद्विदाम्नानुमानिकम् तर्हि आगम अपेक्षया कदाचित् अभ्यासोऽपि वस्तुतत्त्वप्रतिपादनाय वस्तुतत्त्वस्य बोधनाय किं भवति उपकारकं भवति इति। अनुमानप्रामाण्यं पुनरपि निरासयति, अनुमानप्रामाण्यस्य निरासनं करोति, निरसनं कृत्वा आगम अपेक्षया आगमात् भिन्नम् आगम अपेक्षया अपर अभ्यासो नाम प्रमाणमपि किं भवति वस्तुतत्त्वस्य बोधनाय उपकारकं भवति इति अत्र प्रतिपादयति। पदच्छेदः परेषां तत्र परेषाम् असमाख्येयम् अभ्यासाद् एव जायते मणिरूप्यादिविज्ञानं तद्विदां न अनुमानिकम् इति। तद्विदां न अनुमानिकम् इति। यदा एवमस्ति परेषां तर्हि इदानीं विषयः एवमस्ति, वयम् अभ्यासविषये तत्र कथमिति वयं पश्यामः। परेषाम् इत्युक्ते येषां तत्र परिचयः येषां नास्ति अथवा तद् परेषाम् इति अन्यैः इति इदानीम् अर्थं स्वीकरोतु। यदा वयं पूर्णं भवति तदा अवगन्तुं शक्यते। परेषाम् इत्युक्ते परेभ्यः, परेषाम् अन्येषाम् असमाख्येयं। समाख्या इत्युक्ते निर्वचनं कर्तुं योग्यं शक्यम् इति समाख्या इत्युच्यते। समाख्यानम् समाख्या नाम निर्वचनं, विवरणम् इत्यर्थः, प्रतिपादनं, विवरणं। समाख्येयम् इत्युक्ते विवरणं कर्तुं योग्यम् इत्यर्थः, विवरणं कर्तुं शक्यम् इत्यर्थः। समाख्येयम्, समाख्यातुं शक्यते इति समाख्येयम्। न समाख्येयम् असमाख्येयम्, अर्थात् प्रतिपादयितुम् अथवा निर्वचनं कर्तुं यत् न शक्यते तदेव परेषाम् असमाख्येयम्। एतत् सर्वं वस्तुतः कस्य विशेषणमस्ति? मणिरूप्यादिविज्ञानम् इत्यस्य विशेषणमस्ति। मणि नाम रत्नः, रूप्यं नाम रजतम्। मणिः रत्नः, रूप्यं नाम रजतम् इत्यादीनां मूल्यनिर्णयः तदेव वस्तुतः मणिरूप्यादिविज्ञानमिति। मणिरूप्यादि तारतम्यज्ञानम्। यदा उदाहरणाय वयं पश्यामः चेत् यदा उदाहरणार्थं तत्र मणिरूप्यादि एकनिमेषः तत्र यदा मणि अस्ति एकनिमेषः यदा मणि इति भिन्न भिन्न मणि भवति। तद् सर्वमणीनां स्वभावः रत्नानाम् एकः स्वभावः न भवति। यदा वयं पश्यामः चेत् तत्र एकम् उदाहरणं भवतां पुस्तके दत्तमासीत्, अहं तदेव पश्यन् अस्मि एकनिमेषः। अस्तु, यदा वयम् उदाहरणाय पश्यामः, यदा इदानीं किं वदामः, एकरत्नस्य नाम वदतु। यदा वैढूर्यम् इति वा भवतु, अथवा
किं भवति अन्य अन्य पुष्यरागः वा भवतु भिन्न भिन्न यदा रत्नानि भवन्ति नवरत्नानि भवन्ति तत्र एतस्य रत्नस्य एतत् मूल्यं भवति एतस्य रत्नस्य एतत् मूल्यं भवति इति यः अनुभवी भवति यस्य अभ्यासः भवति सः एव तद् वक्तुं शक्नोति यदा अस्माकं हस्ते एवम् आनीय रत्नद्वयम् अस्माकं हस्ते स्थापयित्वा तदनन्तरं वयं तद् एवमेवं पश्यामः इति विहाय तस्य मूल्यं कियदस्ति इति वयं वक्तुं शक्नुमः वा एतस्य मूल्यम् एतावत् भवति एतस्य रत्नस्य मूल्यम् एतस्य रत्नस्य मूल्यम् एतावत् भवति इति यद् विज्ञानमस्ति खलु तद् अन्ये तत् परेषाम् असमाख्येयम् अस्ति तद् अन्ये कर्तुं न शक्नुवन्ति तदेव परेभ्यः वक्तुम् अशक्यत्वात् इति परेषाम् असमाख्येयं मणिरूप्य अथवा रूप्यं नाम रजतं रूप्यं नाम रजतं तस्य रजतस्य तत् स्वीकृत्य रजतं स्वीकृत्य ते वक्तुं शक्नुवन्ति एतस्य रजतस्य क्वालिटी एतावदस्ति एतस्य मूल्यम् एतावत् भवति इति वक्तुं शक्नुवन्ति के वक्तुं शक्नुवन्ति अनुभवी जनाः वक्तुं शक्नुवन्ति तद्विदाम् इति उक्तं तद्विदाम् इति अर्थात् परेषाम् इति इदानीं परेषाम् इत्यस्य अर्थः ज्ञायते परेषाम् इत्युक्ते यस्य मणिरूप्यादिविज्ञानं नास्ति तादृशाः परे तर्हि परेषाम् अथवा परेभ्यः असमाख्येयं वक्तुम् अशक्यम् असमाख्येयम् इत्युक्ते वक्तुम् अशक्यं मणिरूप्यादिविज्ञानं तद्विदाम् तद्विदां मने मणिरूप्यादिविदां येषां मणिरूप्यादिवित् इत्युक्ते कः अर्थः मणिरूप्यादिवित् इत्युक्ते यः तस्य यदा तद्विदाम् इति रत्नपरीक्षकः भवति अथवा रजतपरीक्षकः भवति यस्य तत् ज्ञानं भवति तद्विदां किं भवति तद्विदाम् अभ्यासादेव जायते तद् कथं भवति अभ्यासादेव जायते बहूनां कालानां परिचयादेव जायते अभ्यासः नाम परिचयः तत्र तद् अभ्यासादेव अर्थात् तत्र प्रत्यक्ष पौनःपुन्यात् प्रत्यक्षं वारं वारं तद् दृष्ट्वा किं भवति अभ्यासेन तत् ज्ञायते तद् आनुमानिकं नास्ति एतस्य रत्नस्य वर्णः एवमस्ति तेन कारणेन अस्य मूल्यम् एतावत् भवति इति व्याप्तज्ञान अजन्यत्वात् तद् व्याप्तिज्ञानेन न भवति यदा वयं तत्र उक्तवन्तः न गोशब्दवद् यत्र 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 वह्निः अस्ति तत्र किं भवति धूमः भवति अत्र वह्नेः दाहगत्वमस्ति इत्यादि वयं एतत् व्याप्तज्ञान अजन्यत्वात् इति तद् किं भवति तत्र न आनुमानिकम् अनुमानेन तद् अवगन्तुं न शक्नोति इति तत्र तद् आगमेन अभ्यासेनैव भवति इति तस्य आशयः इत्युक्ते परेषाम् असमाख्येयं मणिरूप्यादिविज्ञानं तद्विदाम् अभ्यासादेव जायते न अनुमानिकम् इति तस्मात् एवमस्ति एवमेव किं भवति धर्मस्थापकाः ऋषयः ते किं कृतवन्तः अभ्युदयाय निश्रेयसे च हेतुरूपेण यत्किमपि उक्तं तत्सर्वं वस्तुतः तेषाम् अंधःकरणेन अनुभवेन परिचयेन अनुभवेन तैः उक्तमस्ति न तु तद् आनुमानिकम् इति
तत्र अभ्यासः एव तेषां तत्र प्रमाणम् इति ऋषीणाम् ऋषयः तपस्वाध्यायनिरताः ऋषयः तपस्वाध्यायनिरताः ऋषयः तेषाम् अंतःकरणप्रसूताः एते सर्वे नियमाः धर्माः तेषाम् अंतःकरणे ते दृष्टवन्तः तेषां तपस्वाध्यायेन च तेषाम् अंतःकरणे ते दृष्टवन्तः अनुभूतवन्तः तद् कथं परिचयेन यथा मणिरूप्यादिविज्ञानम् अन्ये कर्तुं न शक्नुवन्ति इव ते ऋषयः यद् उक्तवन्तः तद् अनुमानेन कर्तुं न शक्यते अर्थात् तत्र धर्माधर्मनियमः धर्माधर्मनियमः अयं धर्मः अयम् अधर्मः इति अनुमानेन शक्यते तदर्थम् आगमः तु अपेक्षितः इति पूर्वम् उक्तम् अस्माभिः अस्यां कारिकायां तदर्थम् अभ्यासः अपि आवश्यकः इति आचार्यः अत्र प्रतिपादयति अभ्यासो नाम प्रमाणमपि अत्र प्रमाणरूपेण अभ्यासः अपि स्वीकृतः तत् स्पष्टम् आचार्यः लौकिकम् उदाहरणं दर्शितवान् यदा यदा रजतमस्ति अथवा यदा मणिः अस्ति तद् दृष्ट्वा एतस्य मूल्यम् एतावत् भवति इति यस्य अभ्यासः अस्ति स एव कर्तुं शक्नोति तद्वत् तपस्वाध्यायनिरताः ऋषयः एव तेषाम् अनुभवेन अभ्यासेन धर्मनियमान् धर्मविषयेपि प्रतिपादयितुं शक्नोति अनुमानेन न भवति इति अत्रापि अनुमानस्य स्थानं नास्ति अनुमानस्य खण्डनं करोति हेतुवातेन एतत् कार्यम् अभ्यासरहितैः अधिगन्तुं न शक्यते इति आचार्यः अत्र प्रतिपादयति एतावत् वयं कृत्वा अत्र वयम् इदानीम् अदृष्टविषये वयम् अग्रिमवर्गे वदामः तर्हि आगमः इति विषयः समाप्तः आगमप्रमाणम् इति अस्माकं विषयः समाप्तः पञ्चकारिकाभिः उक्तं तदनन्तरम् एतत् महत्त्वपूर्णम् अभ्यासो नाम प्रमाणं तस्य कृते 35तमकारिका महत्त्वपूर्णा अस्ति एकया एव कारिकया तत्र उक्तम् अन्यत्र कुत्रापि नास्ति एतत् केवलं वाक्यपदीयस्य एषा एका एव कारिका अभ्यासप्रमाणविषये तद् अन्येषु दर्शनेषु एतत् प्रमाणं नास्ति इति अवगन्तव्यम् अस्माभिः एतावत् अभ्यासप्रमाणपर्यन्तम् उक्त्वा पुनरेकवारं पठित्वा वयम् अत्र तिष्ठामः अग्रिमदिने वयम् अदृष्टप्रमाणविषये चर्चां कुर्मः परेषामसमाख्येयम् अभ्यासादेव जायते मणिरूप्यादिविज्ञानम् तद्विदां नानुमानिकम् तर्हि वयम् अत्र इदानीं तिष्ठामः अग्रिमवर्गः अग्रिमे शुक्रवासरे अस्तु